कृष्णदेवं मुरनरकभिदं वेदवेदान्तवेद्या लोकी भक्ति प्रसिद्धं जदकुलजलदो प्रादुरासीदपारि जस्यासीत् रूपमेवं भवभयहरणे भक्तिवच्च स्वतन्त्रं स्वार्थं लोके प्रकटयति मुदा यस्य नो भूतिहेतु। ओम नमो भगवते वासुदेवाय। ध्यान पुष्पांजलि समर्पयामि। नमो नमः। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच। ऊर्ध्वमूलमधशाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। अधश्वत्थं प्रसृततस्य शाखा गुणा प्रवृत्ता विषया प्रबला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मानुष्यलोके। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। न रूपमस्येह तथोपलभ्यते नान्तो न चादि न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं मासङ्गशास्त्रेण दृढेन चित्वा। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ते प्रसृता पुराणी। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। निर्माणमोह जितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्त्यमूढा पदमव्ययन्त। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। न तद्भासते सूर्य न शशाङ्को न पावक यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। ममेवांश जीवलोके जीवभूत सनातन मनसष्टानीन्द्रियाणि प्रकृतेस्तानि कर्षति। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वर गृहीत्वैतानि संजाति वायुर्गन्धानि वासया। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। उत्क्रामन्तं स्थितं वापि भुञ्जानं विज्ञानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। यदादित्यगतं तेजो जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो वेदि मामकम्। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। कामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वा सोमो भूत्वा रसात्मकः। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितो प्राणपानो समायुक्तः पचाम्यन्नं चतुर्भुजम्। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। ॐ सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमापोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेद विदेव च। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। द्विमो पुरुषो लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। उत्तमः पुरुषस्त्वन्य परमात्मेति दाहृतः जो कलो जो लोकत्रयमाविश्य विवर्त्यव्यईश्वरः। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। यो मामेव वशं मूढो जानाति पुरुषोत्तमः स सर्वविद् भजति मां सर्वभावेन भारत। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय। श्रीमद्भगवद्गीता ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगः श्री वासुदेवार्पणमस्तु।